अभिवादये अहमस्मि गवीषद्विवेदी अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। नैर्वाचनिकप्रक्रियारतेभ्यः राज्येभ्यः अद्य विशेषदिनम्। असम पश्चिमबङ्गाल केरलं तमिलनाडु पुदुच्चेरी इत्यत्र निर्वाचनपरिणामाः अद्य भवेयुः प्रकाशिताः। प्रातः 8:00 पोस्टल बैलेट इत्यनेन समारब्धा भवेत् मतगणना। पश्चिमबङ्गालराज्ये मतगणनाम् आलक्ष्य निर्वाचनायोगस्य सञ्चेतना। त्रिस्तरीयसुरक्षायां सत्यामपि मुख्यकार्यपालकाधिकारिणः अस्ति सञ्चेतना। मतगणनाकेन्द्रेषु अयोग्यं किमपि भवेत् तर्हि केन्द्रीयबलस्य भविष्यति उत्तरदायित्वम्। लिपुलेख दर्रा इत्यत्र नेपालं प्रति भारतस्य कठोरम् उत्तरम्। 54,990-तमवर्षतः कैलासमानसरोवरयात्रायै भारतस्य पारम्परिकमार्गः एषः। एकपक्षीयः विवादः अस्वीकृतः। प्रवर्तमाने मे मासे देशस्य विभिन्नभागेषु जायमाना वृष्टिः। अतिवृष्टिकारणेन तापमानं न्यूनताङ्गतम्। अद्यापि तीव्रवातिपरा झञ्झावातपरा च अस्ति नारङ्गवर्णीया सञ्चेतना। ईरान देशेन सह संघर्षावधौ ट्रम्प इत्यस्य वक्तव्यं समक्षमागतम्। होर्मुज इत्यत्र निरुद्धानाम् उडुपानां सहायतार्थम् अभियानं समारभेत संयुक्तराज्यामेरिकादेशः। इटली देशस्य यानिक सिनर इत्यनेन टेनिस क्रीडकेन अजस्रं 5 वारं एटीपी मास्टर्स 1000 इत्येतत् कीर्तिमानं विजित्य रचितं कीर्तिमानम्। अलेक्जेंडर ज़्वेरेव इत्येतं पराजित्य मैड्रिड ओपन इत्याख्यं कीर्तिमानं हि समर्जितम्। असम केरलं तमिलनाडु पश्चिमबङ्गाल इति 4 राज्येषु अथ पुदुच्चेरी केन्द्रशासितप्रदेशे सञ्जातविधानसभानिर्वाचनपराणां मतानां गणना अद्य प्रातः 8:00 आरभते। असमराज्यस्य 26,अधिकैकशत आसनेभ्यः, केरलं राज्यस्य 40,अधिकैकशत आसनेभ्यः, पुदुच्चेरी केन्द्रशासितप्रदेशस्य च 30 आसनेभ्यः मतदानम् एप्रिल मासस्य 9 दिनाङ्के जातमासीत्। अनेन सहैव तमिलनाडुराज्यस्य 34,अधिक-200 आसनेभ्यः एप्रिल मासस्य 23 दिनाङ्के, पश्चिमबङ्गालस्य च 93,200 आसनेभ्यः चरणद्वये एप्रिल मासस्य 23-29 च दिनाङ्कयोः मतदानं जातमासीत्। द्वयोः चरणयोः सम्पन्नस्य पश्चिमबङ्गालविधानसभानिर्वाचनस्य मतगणना फलता विधानसभासनं विहाय अद्य प्रातः 8:00 आरभते। तावत् निर्वाचनायोगेन समस्तराज्ये सुरक्षायाः दृढा व्यवस्था विहिता अस्ति, येन मतगणना सुचारुतया सुरक्षिततया च सम्पद्येत। राज्ये आहत्य 77 मतगणना केन्द्राणि कृतानि सन्ति। प्रत्येकस्मिन् केन्द्रे च सुरक्षाबलानां सन्नद्धता विहिता अस्ति। अथ सुरक्षाकक्षस्य रक्षायै अपि बहुस्तरीया व्यवस्था कल्पिता अस्ति। निर्वाचनायोगेन मतगणना केन्द्राणि निकषा निषिद्धक्षेत्राणां घोषणा अपि कृता अस्ति। संवेदनशीलक्षेत्रेषु अतिरिक्तसैन्यबलस्य अपि समायोजनं तत्र कृतङ्गतम्। अवधेयमस्ति यत् एतस्मिन् निर्वाचने प्रतिशतं 92.93 मतदानं मानाङ्केन अङ्कितम् अभवत्, यद्धि राज्यस्य इतिहासे अधिकतमम् अस्ति। एतस्मिन् निर्वाचने टीएमसी भाजपा इत्यनयोः दलयोः मध्ये संघर्षः स्यात् इत्थम् आकल्यमानमस्ति। पश्चिमबङ्गालराज्ये मतगणनाम् आलक्ष्य निर्वाचनायोगेन सञ्चेतना प्रकाशिता अस्ति। त्रिस्तरीयसुरक्षायां सत्यामपि मुख्यकार्यपालकाधिकारिवर्येण सञ्चेतना प्रकाशिता यत् मतगणनाकेन्द्रेषु किमपि यदि अयोग्यं भवेत् तर्हि केन्द्रीयबलस्य एव उत्तरदायित्वं भविष्यति इति।
पश्चिमबङ्गालस्य राजनीतिकघटनाक्रमेषु विधानसभायां नेतृप्रतिपक्षः भाजपादलस्य च प्रत्याशी शुभेन्दुः अधिकारी भवानीपुरे लक्ष्मीनारायणमन्दिरे पूजार्चनां विहितवान्। नन्दीग्राम भवानीपुर इत्यनयोः विधानसभासनयोः निर्वाचनरणे असौ अवतीर्णः अस्ति। एतदवसरे तेन सह दलस्य अनेके स्थानीयनेतारः समर्थकाः चापि उपस्थिताः अभवन्। तत्रावधौ दर्शनं विधाय असौ स्वविजयं प्रबलतया प्रतिपादयन् पश्चिमबङ्गाले पुनः विधिव्यवस्थां स्थापयितुम् अपि उक्तवान्। रक्षामन्त्री राजनाथसिंहः प्रयागराजस्य यात्राक्रमे नॉर्थ टेक सिम्पोजियम 2026 इत्येतस्य अन्तर्गतम् आयोजितायां रक्षा त्रिवेणी संगम प्रदर्शिन्यां भागग्रहणं कुर्यात्। सहैव अरैल इत्यत्र भारतीयसेनया आयोजिते सांस्कृतिकसमारोहे अपि मुख्यातिथिरूपेण सम्मिलितः भवेत्। अद्य अर्थात् मे मासस्य 4 दिनाङ्के असौ न्यू कैंट इत्याख्ये क्षेत्रे प्रदर्शिन्याः उद्घाटनं कुर्यात्। एतत् हि आयोजनम् अद्य प्रभृति 6 दिनाङ्कं यावत् प्रचलिष्यति। एतस्मिन् त्रिदिवसीये समारोहे सेनायाः वरिष्ठाधिकारिणः, प्रशासनस्य अधिकारिणः, रक्षाविशेषज्ञाः, उद्योगजगता च सम्बद्धाः जनाः उपस्थिताः भवेयुः इति। भारतीय सेनायाः दलं ह्यः भारत कम्बोडिया द्विपक्षीय सैन्याभ्यासस्य सेन्बेक्स द्वितीय इत्यस्य संस्करणार्थं प्रस्थितमासीत्। अथ अयमभ्यासः अद्य अर्थात् मे मासस्य 4 दिनाङ्कतः एतस्यैव मासस्य 17 दिनाङ्कं यावत् कम्बोडिया देशस्य कम्बोङ्गू इति प्रान्तस्थिते तेचो सेन फ्नोम थॉम मरेस प्रोव रॉयल कम्बोडियाई एयरफोर्स ट्रेनिंग सेंटर इत्यत्र आयोजितं भवेत्। अस्य अभ्यासस्य मुख्यमुद्देश्यम् उपपरम्परागतवातावरणे सञ्चालनाय निर्माणस्तरे संयुक्तप्रशिक्षणप्रदानमस्ति इति। बेङ्गलूरु स्थितस्य नैजस्य अन्तरिक्षक्षेत्रीयस्य गैलेक्सी आई इत्याख्यस्य उद्यमसमवायस्य मिशन दृष्टि इत्याख्यमभियानं सफलतापूर्वकं प्रक्षिप्तम् अभवत्। 1200 किलोग्राम भारयुतः एषः उपग्रहः फाल्कन 9 इत्याख्येन प्रक्षेपास्त्रेण कैलिफोर्नियातः अन्तरिक्षं प्रति प्रेषितः अस्ति। प्रायः 5 वर्षाणां परिश्रमेण अथ देशे एव कृतेन अनुसन्धानेन एतत् अभियानं सज्जीकृतमस्ति, यस्मिन् इन्स्पेस इत्यस्य अपि विशेष सहयोगः वर्तते। मिशन दृष्टि इत्याख्यस्य अभियानस्य वैशिष्ट्यम् एतस्य ऑप्टोसार प्रविधिः अस्ति, यः हि ऑप्टिकल इमेजिंग सिंथेटिक अपर्चर रडार इत्येते द्वे अपि एकस्मिन् पटले संयोजयति। अनेन सर्वेषु ऋतुषु रात्रिकालीनानि उच्चगुणवत्तायुतानि चित्राणि उपलब्धानि भवेयुः। एषः उपग्रहः कृषि आपदाप्रबन्धन सीमा निरीक्षणादिकं समेत्य अनेकेषु क्षेत्रेषु स्पष्टं विश्वसनीयं च विवरणम् उपलब्धं कारयेत्। एतेन हि सफलप्रक्षेपणेन अन्तरिक्षक्षेत्रे भारतस्य नैजसमवायानां वर्धमानायाः भूमिकायाः वैश्विकसहभागितायाः च शक्तिः समक्षम् आयाता इति विशेषः। प्रधानमन्त्री नरेन्द्र मोदी अपि विश्वस्य प्रथमस्य ऑप्टोसार इति उपग्रहस्य मिशन दृष्टि इत्याख्यस्य सफलप्रक्षेपणस्य प्रशंसां कुर्वन् सामाजिके सञ्चारपटले एक्स इत्यत्र लिखितवान् यत् गैलेक्सी आई इत्यस्य मिशन दृष्टि इति अस्माकम् अन्तरिक्षयात्रायां विशिष्टः उपलब्धिः अस्ति। विश्वस्य प्रथमे ऑप्टोसार इति उपग्रहे भारते बृहत्तरे निजस्तरे निर्मितस्य उपग्रहस्य सफलं प्रक्षेपणं नवाचाराय राष्ट्रनिर्माणाय च अस्माकं यूनां तीव्रेच्छायाः प्रमाणमस्ति। गैलेक्सी आई इत्यस्य संस्थापकेभ्यः समस्तगणाय च हृदयेन वर्धापनानि शुभकामनाः च सन्तु इति। लिपुलेख दर्रा इत्यत्र नेपालं प्रति भारतेन कठोरम् उत्तरं प्रदत्तमस्ति। विदेशमन्त्रालयेन तावदुक्तं यत् एषः भारतस्य पारम्परिकः मार्गः 54,990-तमवर्षतः कैलासमानसरोवरयात्रायै अस्ति। अथ अयं विवादः एकपक्षीयः अस्ति, एतस्मादेव अयम् अस्वीकृतः इति। प्रवर्तमाने एतस्मिन् मे मासे देशस्य विभिन्नभागेषु वृष्टिः जायमाना अस्ति।
तत्र अतिवृष्टिकारणेन तापमानं न्यूनतां गतमस्ति। अद्यापि तीव्रवातपरा, झञ्झावातपरा च नारङ्गवर्णीया सञ्चेतना ऋतुविज्ञानविभागेन प्रकाशिता अस्ति इति। इटली देशस्य यानिक सिनर इत्यनेन टेनिस् क्रीडकेन अजस्रं 5 वारं ATP मास्टर्स् 1000 इत्येतत् कीर्तिमानं विजित्य कीर्तिमानं रचितमस्ति। अलेक्जेंडर ज़्वेरेव इत्येतं पराजित्य मैड्रिड ओपन इत्याख्यं कीर्तिमानम् असौ समर्जितवान्। सम्प्रति च अवलोकयन्तु अद्यतनं सुभाषितम्। को हि भारः समर्थानां, किं दूरं व्यवसायिनां, को विदेशः सुविद्यानां, कः परः प्रियवादिनां। कुशल व्यक्ति के लिए कोई कार्य कठिन नहीं होता। उद्योगी लोगों के लिए कोई लक्ष्य दूर नहीं होता। शिक्षित व्यक्ति के लिए कोई देश विदेश नहीं होता और मधुर भाषी के लिए कोई पराया नहीं होता। For skilled people, no task is difficult. For hard-working people, no goal is too far. For educated people, there is no difference between their own country and abroad. And for those who speak kindly, no one is a stranger. एतथि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।